अथ नवग्रहस्तवः व्यासकृतः। व्यास उवाच शृणुष्व द्विज शार्दूल सूर्यस्तोत्रं महाफलं यच्छ्रुत्वा च पठित्वा च सर्वपापैः प्रमुच्यते। सूर्यः अथ सूर्यस्तोत्रम् सूर्याष्टोत्तरशतनामस्तोत्रम् ओंकाररूपो भगवान् भास्करश्च विकर्तनः सूर्यो रविः काश्यपेयो भानुर्दिनकरः प्रभो लोकप्रकाशकः साक्षी श्रीमाल्लोकदिगीश्वरः गभस्तिमाले सप्ताश्च त्रिगुणः कमलासनः ग्रहेश्वरो गुणाधारो ब्रह्म विष्णु शिवात्मकः ज्योतिष्मान् ज्योतिषां नाथो ब्रह्मा ब्रह्मण दैवतः त्रैगुण्यनायको दिव्यो लोकबन्धुर्भयापः तिमिरारी रश्मिमाले सहस्रकिरणः करे शूरः करीन्द्रो मैत्रेयः केवलात्मार्यमामलः पद्मप्रकाशको धाता विष्णुस्त्वष्टांशुरेव च वेदात्मा वेदविद्यश्च यमकर्ताश्विनीपते न सत्यदत्र जनको ज्ञानज्योतिः सनातनः पूषा विवस्वानादित्यो द्वादशात्मा दिवाकरः अस्करः प्रभाराशि रोगः रुक्चिकित्सकः महौषधस्मृतिः पुण्यः परमार्थस्मर्तार्तिः ऋषिस्तुत्यो जपप्रीतो गायत्री जनको व्यय गायत्री जपसुप्रीता स्त्रीसन्ध्या परसुप्रिया शिवपूजक सुप्रीतो विष्णुपूजक सुप्रिया गंगा स्नान प्रिय प्रेतो दुर्गा जपसुहृद्वरः पितृमातृभक्ति भक्तो धर्मो धर्मात्मा दण्डकृत् रक्तवर्णः श्यामवर्णो धवलः कालभेदतः स्वयंभूरन्नदो वारे प्रदो यरुणसारथि पिता पितामहो देवो दक्षिणाशापतिः सुरुक् आकाशरत्नं तरणिश्चित्रभानुर्विरोचनः मार्तण्डकोर्को वायुकर्ता सम्यग् ज्ञाता कृपामयः प्रातर्मध्याह्न सायाह्ने सन्ध्यावन्दनकृत्प्रियः प्रातर्ब्रह्मण हस्ताब्जा जलाञ्जलि सुखी सदा तपनस्तापनो विश्वस् तीर्थोदय उदारदे भूरसग्राहकश्चेते सूर्यनाम शतं परं फलश्रुते साष्टकं कथितं तुभ्यं पापरोगहरं परं सर्वज्वरप्रशमनं सर्वव्याधि महौषधं पवित्रं पुण्यदं पुण्यं यः पठेत् सुसमाहितः तस्य सर्वार्थसिद्धे स्याद् यद्यन्मनसि वर्तते उत्पन्नेषु यरिष्टेषु संकल्प्येदं पठेत् शुभं तदा तस्यारिष्टशान्तिर्भवत्येव न संशयः रविप्रियदिने पुण्ये रविं सम्पूज्य यः पठेत् स रविर्मण्डलं भित्त्वा याति ब्रह्मयनागतिम् इति सूर्यस्तोत्रम् अथ वक्ष्ये शशिस्तोत्रम् तच्छृणुष्व मुदान्वितः शशिः अथ शशिस्तोत्रम् चन्द्राष्टोत्तरशतनामस्तोत्रम् चन्द्रामृतमयः श्वेतो विदुर्विमलरूपवान् विशालमण्डलः श्रीमान् पीयूषकिरणः करे
द्विजराजः शशधरः शशे शिव शिरोगृह क्षीराब्धितनयो दिव्यो महात्मामृतवर्षण रात्रिनाथो द्वन्द्वहर्ता निर्मलो लोकलोचन चक्षुराराधजनकस्तारापतिरखण्डिता षोडशात्मा कलानाथो मदनः कामवल्लभ हंसः स्वामी क्षीणवृद्धो गौरः सतत सुन्दर मनोहरो देवभोग्यो ब्रह्मकर्म विवर्धन वेदप्रियो वेदकर्म कर्ता हर्ता हरो हरिः उद्धर्ववासे निशानाथः सिंगार भावकर्षण मुक्तिद्वारं शिवात्मा च तिथिकर्ता कलानिधे औषधे पतिरब्जश्च सोमो जैवात्रिकः शुचिः मृगाङ्को ग्लौः पुण्यनामा चित्रकर्मासुरार्चिता रोहिणीशो बुधपिता अत्रेयः पुण्यकीर्तकः निरामयो मन्त्ररूपः सत्यो राजाधनप्रदः सौन्दर्यदायको दाता राहो ग्रास पराङ्मुखः शरण्यः पार्वती बालभूषणं भगवानपि पुण्यारण्यप्रियः पूर्णः पूर्णमण्डलमण्डितः हास्यरूपो हास्यकर्ता शुद्धः शुद्धस्वरूपकः शरत्कालपरिप्रेतः शारदः कुमुदप्रियः द्युमणिर्दक्षजामाता यक्ष्मारे पापमोचनः इन्दुकलङ्कनाशे च सूर्यसङ्गमपण्डितः सूर्योद्भूतः सूर्यगतः सूर्यप्रियः परः परः स्निग्धरूपः प्रसन्नश्च मुक्ताकर्पूरसुन्दरः जगदाह्लादसन्दरसो ज्योतिःशास्त्रप्रमाणकः सूर्याभावदुःखहर्ता वनस्पतिगतः कृते यज्ञरूपो यज्ञभागे वैद्यो विद्याविशारदः रश्मिकोटिर्दीप्तिकारे गौरवानोरिते द्विजा फलश्रुते नाम्नामस्तोत्तरशतं चन्द्रस्य पापनाशनं चन्द्रोदये पठेद्यस्तु स तु सौन्दर्यवान् भवेत् पौर्णमास्यां पठेदेतं स्तवं दिव्यं विशेषतः स्तवस्यस्य प्रसादेन त्रिसन्ध्या पठितस्य च सदा प्रसादास्तिष्ठन्ति ब्राह्मणाश्च द्विजोत्तमा श्राद्धे चापि पठेदेतं स्तवं पीयूषरूपिणं तत्तु श्रद्धमनन्तं च कलानाथ प्रसादतः दुःस्वप्ननाशनं पुण्यं दाहज्वरविनाशनं ब्राह्मणाद्या पठेयुस्तु स्त्रीशूद्रः शृणुयस्तथा ब्राह्मणा शृणुयश्चापि लभेयुश्च समं फलम् इति शशिस्तोत्रम् अथन्ये शान्तु नामानि स्तोत्ररूपाणि मे शृणु मङ्गलः अथ मङ्गलस्तवम् मङ्गलैकविंश नामानि मङ्गलस्य स्तवं वक्ष्ये सर्वमङ्गलदायकं मङ्गलो भूमिपुत्रश्च रक्ताङ्गोरुणलोचनः अंगारको दीप्तारः शस्त्रपाणिरिणापः मेषराश्यधिपो रक्तो रक्ताम्बरधरस्तथा शूकरस्य दीपो देवो यत्र मङ्गलवृत्तिदा समुद्रशोषकश्चैव वह्निनेत्रः प्रतापवान् धनदः प्रेतवदनः प्रलयात्मा प्रमोदनः फलश्रुतिः इत्येकविंशतिं नाम्नां मङ्गलस्य तु यः पठेत्
स एव निर्ऋणो भूत्वा धार्मिकश्च धनी भवेत् सम्पूज्य रक्तपुष्पेण मङ्गलाहे च मङ्गलम् स्तवमेतं पठित्वा तो निर्ऋणसन्धनी भवेत् इति मङ्गलस्तवम् अथ वक्ष्ये बुधस्यापि स्तोत्रं बुद्धिविवर्धनम् बुधः अथ बुधस्तोत्रम् बुधैकविंशनामानि बुधो गौरतनुः सम्यो मानवेशः शुभाननः शुभग्रहः पुण्यकीर्तिस्तारेयश्च इलापतिः पुरूरवपिताधीरः कुमारो राजवल्लभः राजपुत्रो राज्यदाता ब्रह्मराजा उषर्बुधः द्वन्द्वरस्य दीपश्चैव सिंहरस्य दीपस्तथा नवग्रह प्रियश्चेति नाम्नामेवैकविंशतिम् फलश्रुतेः बुधस्य या पठेदेतां स यात्रायां सुखं लभेत् गृहस्थस्य प्रसन्नः स्युः पुत्रवान् धनवान् भवेत् धर्मज्ञानं च पाण्डित्यं जायते तस्य सर्वशः इति बुधस्तोत्रम् अथ वक्ष्ये गुरुस्तोत्रम् जाबाले शृणु कथ्यते गुरुः अथ गुरुस्तोत्रम् गुरु सप्तविंशनामावलिः देवाचार्यो गुरुर्देवा कमनीयः सुरेश्वरः वाचस्पतिः पंडितश्च सर्वशास्त्रवरः सुरः धिषणो गीस्पतिर्ब्रह्मा ब्रह्मणश्च बृहस्पतिः श्रीमान्नाङ्गिरसस्तारा वल्लभो जीवनप्रदः ज्येष्ठो ज्येष्ठग्रहो विज्ञो धनुर्मीनाधिपो जयः शुभग्रहो यज्ञकर्ता कृतिचित्रशिखण्डिजः फलश्रुतेः नामान्येतानि जीवस्य पाद्यानि सप्तविंशतिः बुद्धिवृद्धिकराण्याहुः प्रसादेन बृहस्पतिः ब्राह्मणो वेदविज्ञस्यादन्येषां शोचितं फलम् यत्रायं मङ्गलश्चापि स्तवराजो बृहस्पतिः इति गुरुस्तोत्रम् शृणुष्व द्विजशार्दूल शुक्रनामानि सम्प्रति शिवावताररूपस्य दैत्याचार्यस्य धीमतः शुक्रः अथ शुक्रस्तोत्रम् शुक्र सप्तविंशनामानि शुक्रो दैत्यगुरुः श्रीमान् कविः कव्यश्च भार्गवः सितः शुक्लः शुचिर्विप्रो महात्मा शङ्करः प्रभु उशना उत्तमौजाश्च उदये उज्ज्वलत्प्रभः ऊर्जस्वी वृषराशेषस्तुलारस्य दीपस्तथा मृतसञ्जीवको ज्ञाता विद्या विनय पंडिता सद्ग्रह साधुशीलश्च ययाते श्वशुरो वचे फलश्रुतिः एतानि कविनामानि प्रोक्तानि सप्तविंशतिः पठ शृणुष्व जाबाले पाठय श्रावयापि च शुक्राचार्यस्तवं यस्तु पठेत् शुक्रदिनेषु च तस्य प्रीतो भवेत् शुक्रः श्वेतपुष्पैश्च पूजितः शतावृत्तिं पठन्नस्य कविर्भवति नान्यथा प्रत्यहं भक्तिभावेन यः पठेत् सुसमाहितः तस्य धर्मे शुभा बुद्धिर्भवत्येव न संशयः इत्येतत् कथितं स्तोत्रं शुक्राचार्यस्य भास्वतः इति शुक्रस्तोत्रम् अथ वक्ष्ये शृणु स्तोत्रं शनेश्वरसुतस्य शनिग्रहो भवद्येन
तुष्टशुभवरप्रदः शनिः अथ शनिस्तोत्रम् सूर्यपुत्रः शनिः श्यामो मन्दो मन्दः शनैश्चरः छायागर्भोद्भवो वीरो दीर्घवक्त्रः प्रतापवान् एकाक्षः सर्वसञ्चारे दीर्घवासी शुभाक्षरः एतानि शनिनामानि यः पठेत् प्रयतो नरः फलश्रुतिः तस्याष्टमगतोऽप्येष भवेदेकादशवत् शनिवारे तु सम्पूज्य शनिं सूर्याच्युतं नरः लभते वाञ्छितं सर्वं ग्रहारिष्टविनाशदं प्रत्यहं प्रातरुत्थाय यः पठेत्तु शनेस्तवम् तस्य सर्वे ग्रहाः साधु भवन्ति सुखदायका इति ते कथितं विप्र शनिस्तोत्रं महद्गुणम् इति शनिस्तोत्रम् राहुनामन्यतो वक्ष्ये राहुप्रीतिकराणि च राहु अथ राहुनामाष्टकम् पीयूषपाये मस्ताख्यो राहुर्भिन्नगतेस्तमः उपरागग्रह पुण्य चरित्र पुत्रवद्भया फलश्रुतिः राहुनामाष्टकमिदं राहुप्रीतिकरं परम् यः पठेत् शृणुयाद्वापि राहुदोषेण सोऽन्वितः इति राहुनामाष्टकम् केतूनां मन्यथो वक्ष्ये जावाले शृणु भक्तितः केतुः अथ केतूनामानि सैनिकेयो धूमनामा दीर्घाङ्गुबो रूपवान् स्कन्दरूपतनुः केतुर्महाभीमग्रहो ग्रहः शेषग्रहाख्यो नवमा ग्रहश्चेति द्विजोत्तमा फलश्रुतिः केतूनाञ्चारुनामानि कथितानि मया तव केतुप्रीतिकराण्याहो पुत्रसम्पत्प्रदानि च इति केतूनामानि नवग्रहस्तवस्य फलश्रुतिः नवग्रहाणामेते वै स्तवः सर्वे निरूपितः पुण्यः पापहरः सर्वे श्राव्यपाद्या प्रयत्नतः नवग्रहस्तवाध्यायम् यः पठेत् प्रातरुत्थितः प्रदक्षिणः ग्रहस्तस्य सूर्यचन्द्रादयो द्विजा धनं धान्यं धरां धर्मं कीर्तिमायुर्यशः श्रियं पुत्रान् पौत्रान् शुभां भार्यां गोविन्देन तिमुत्तमाम् अन्तकाले च गङ्गायां मरणं ददते ध्रुवं दुःस्वप्ननाशनः सर्वे ज्ञातिश्रेष्ठ्य प्रसादकः पितॄणां प्रीतिदायिते नवग्रह महास्तवः इति बृहद्धर्मपुराणान्तर्गते नवग्रहस्तवः बृहद्धर्मपुराणम् उत्तरखण्डः अध्याय 11